ओम हरि ओम नमः। ओम हरि ओम गयमारंभ नमः। शुभाय भवन्तु शुभानि भवन्तु। नमो देवेभ्यो धूपं धुवाहं देवं स्वाहा धूपार्थ्यागमन्यकं ददा नमो हरि ओम नमः। अखण्डमण्डलकार स्वाहा अष्टम देवते कर्माणं गोत्रगण परमात्मनेभ्यो नमः। ओम गंगणपतये स्वाहादकं गंगणपतये। ओम गंगणपतये स्वाहादकं गंगणपतये। ओम वैद्यनामाग्न वैद्यनामाग्ने आसनभ्यो नमः। ओम वैद्यनामाग्ने पदासनेभ्यो नमः। ओम वैद्यनामाग्ने संसर्गग्रहदुषाभिलपनार्थे उत्तरोत्तर लाभ पितृदेवताभ्यो विषय संक्रांत कर्मार्थ संक्रांत पुरुषाय संतुष्टे भवदेवः।